नमस्कारः प्रिय छात्राः अत्र संस्कृत कक्षायां भवतां सर्वेषां स्वागतम् अहम् अग्निमित्र शास्त्री मया सह वर्तते कृपाशंकर जाट महोदयः बालकः अद्य वयं षष्ठी कक्षायाः चतुर्विंशं पाठं पठिष्यामः स अस्ति अमरकोशः बालकः अस्मिन् पाठे वयं भूमि नामानि मनुष्य नामानि च कानि सन्ति इति विषये विस्तृत रूपेण पठिष्यामः छात्राः एषः पाठः अमरकोशः अस्ति अमरकोशः संस्कृत भाषायाः कोशः वर्तते अस्मिन् ग्रन्थे नामानि अर्थात पर्यायवाचिनः शब्दाः वर्तन्ते अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता इति कथनानुसारं व्याकरणस्य शब्दकोशस्य च महत्त्वं स्पष्टं प्रतिभाति यथा राज्ञां कृते प्रतिपदं कोशस्य धनस्य महान् उपयोगः तथैव विदुषां कृते अपि प्रतिपदमर्थज्ञाने कोशस्य महती अपेक्षा भवति अस्य अयं भावः अर्थात व्याकरणेन कोश इत्यनेन च वयं संस्कृत भाषां सम्यक्तया ज्ञातुं शक्यते कोश ज्ञानेन शब्द ज्ञानं भवति संस्कृत साहित्ये अमरसिंह प्रणीतस्य अमरकोशस्य प्रसिद्धि सर्वेभ्यो अधिका अस्ति अमरकोशे त्रीणि कांडानि सन्ति तत्र आहत्य पञ्चदशोत्तर पञ्चदशशतश्लोकाः सन्ति प्रिय छात्रा अमरकोश ग्रन्थः श्लोकेषु वर्तते अत्र ये शब्दाः सन्ति ते श्लोक माध्यमेन तत्र दीयते आगच्छ वयम् अमरकोश इत्यस्य मंगलाचरणं पठामः अस्य भावार्थमपि ज्ञास्यामः यस्य ज्ञानदया सिन्धु रगाधस्य नघा गुणा सेव्यतामक्षयो धीरा स श्रिये चामृताय च भावार्थ अर्थात यस्य परमात्मनः गहन सागरमिव ज्ञान दया धीरता निष्पापादयः गुणा सन्ति सः नाशरहितः परमात्मा लक्ष्म्याः अमृताय च प्राप्तये सेवनीयो अस्ति अर्थात प्रिय बालकः परमात्मा सागरमिव गहनम तथा च बहुगुण युक्तः वर्तते स नाशरहितः परमात्मा अस्माभिः लक्ष्म्या प्राप्तये अमृताय अर्थात मोक्ष कामनया च सेवनीयो अस्ति तस्य एव भक्ति अस्माभिः करणीयम् विद्यार्थिनः अत्र अस्माकं पाठे भूमेर नामानि सन्ति श्लोकपूर्वकं अत्र भूमेर नामानि दत्तानि सन्ति आगच्छ वयम् अत्र भूमेर नामानि जानीमः भोर्भूमिरचलानन्ता रसा विश्वं भरास्थिरा धरा धरित्री धरणी क्षोणिर्जा काश्यपीक्षिति सर्वं सहा वसुमती वसुधोर्वी वसुंधरा गोत्रः कुः पृथिवी पृथिवी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गोरिला कुंभिनी क्षमा भूतधात्री रत्नगर्भा जगति सागरांबरा विद्यार्थिनः अत्र एषु श्लोकेषु
भूमेः अष्टात्रिंशत् नामानि सन्ति, आगच्छ, ते के सन्ति, वयं पठामः। भू, भूमि, अचला, अनंता, रसा, विश्वंभरा, स्थिरा, धरा, धरित्री, धरणी, क्षोणी, जा, काश्यपी, क्षिति, सर्वंसह, वसुमती, वसुधा, उर्वी, वसुंधरा, गोत्रा, कुहु, पृथ्वी, पृथ्वी, क्षमा, अवनी, मेदिनी, मही, विपुला, गह्वरी, धात्री, गोह, इला, कुंभिनी, क्षमा, भूतधात्री, रत्नगर्भा, जगति, सागरांबरा, इत्येतानि अष्टत्रिंशत् भूमेः नामानि सन्ति। आगच्छ, अधुना वयं मनुष्यनामानि कानि सन्ति इति पठामः। मनुष्या मानुषा मर्त्या, मनुजा मानवा नराः, स्योपमांसः पञ्चजना, पुरुषा पुरुषा नरः। अत्र मनुष्याणाम् एकादश नामानि सन्ति। श्लोक अनुसारेण मनुष्याः, मानुषाः, मर्त्याः, मनुजाः, मानवाः, नराः, पुमांसः, पञ्चजनाः, पुरुषाः, पूरुषाः, नरः, इत्येतानि एकादश मनुष्याणां नामानि सन्ति। प्रिय छात्राः, युष्माभिः अत्र भूमेर्नामानि, मनुष्यनामानि एतेषां श्लोकमाध्यमेन स्मरणं कर्तव्यं, तथा च अमरकोश इति संस्कृत साहित्यस्य प्रमुख कोशग्रन्थः अस्ति, अस्य विषये अधिकम् अध्ययनं करणीयम्। अस्तु, धन्यवादः, पुनर्मिलामः।